गोपिका जीवनस्मरणं गोविन्द गोविन्द। हर नमः पार्वतीपतये। हर हर महादेव। जानकीकान्तस्मरणं जय जय राम राम। सद्गुरुस्वामिनः जय। आञ्जनेयस्वामिनः जय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तन्नमामि गजाननम्। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। ततः श्रीमच्छङ्कराचार्यादि गुरुपरम्परानुसन्धेये दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीम् अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः। योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातम् अमूमुचत्। श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंस्यमेतदखिलं ज्ञानं परं गीयते। यत्र ज्ञानविरागभक्तिसहितैः नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विपठन् विचारणपरः भक्त्या विमुच्येन्नरः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। नमो धर्माय महते नमः कृष्णाय वेधसे। ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्ष्यामि शाश्वतान्। बुद्धिर्बलं यशोधीर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनूमत्स्मरणात् भवेत्। श्रीहरे नमः। ॐ नमो भगवते वासुदेवाय। श्रीहरे नमः. எல்லாருக்கும் நமஸ்காரம். இன்றைய தினம் விரோதி நாம சம்வத்சரம், உத்தராயணம், வசந்த ருத்து, அதில் மேஷ மாதம், சித்திரை மாதம். இன்றைய தினம் சுக்ல தசமி, மக நட்சத்திரம், ஞாயிற்றுக்கிழமை மே 3 2009. நல்ல புண்ணிய தினத்தில் இன்றைக்கி ஸ்ரீமத் பாகவதத்தில் பிரதம ஸ்கந்தத்தில் 13வது அத்தியாயத்தை இன்றைக்கி நம்ம அத்தியனம் பண்ண போகிறோம். போன தடவை 12வது அத்தியாயத்தில் பிரதமஸ்கந்தத்தினுடைய துவாதசோத்தியாயத்தில் பரீட்சித்தினுடைய ஜென்மத்தையும் அவன் எப்படி ஸ்ரீமத் பாகவதத்தை கேட்க முடியாச்சு, அவனுடைய கதையை பகவான் எப்படி அவனை கர்ப்பத்துக்குள்ளே பூந்து, உத்தரையனுடைய கர்ப்பத்துக்குள்ளே பூந்து அவனை ரட்சிச்சாள்ங்கிறத சுருக்கமாக இன்னொரு தடவை 12வது அத்தியாயத்தில் சொன்னாள் சூதர் சௌனகாதிகளுக்கு. இந்த 13வது அத்தியாயத்தில் ஒரு சூத புராணிகர் நைமிஷாரண்யத்தில் சொல்லிட்டு வராள். அதில் விதுரர் தீர்த்த யாத்திரை போயிட்டு வந்தவரை எல்லாரும் எதிர்கொண்டு அழைச்சாள். இது மகாபாரத போரெல்லாம் முடிஞ்ச பிறகு ஹஸ்தினஹான்னுட்டு அந்த வம்சத்தில் இருந்த ஒரு ராஜா அங்கே ஒரு பெரிய நகரத்தை நிர்மாணம் பண்ணான் டெல்லிக்கு வடக்க. அதனால் அஸ்தினபுரம்னு பேர். அஸ்தினாபுரம்னு சொல்வாள், அஸ்தினபுரம்னு சொல்வாள். அதாவது புரு வம்சத்தில் வந்தவாள் இவாள்னா. யயாத்தின்னு ஒரு பெரிய மகாராஜா, மகாபாரதத்தில் யயாத்தியை பற்றி ரொம்ப சொல்லியிருக்காள். அந்த யயாத்தியினுடைய பிள்ளை புரு, அதனால தான் இது புரு வம்சம்னு பேர். இந்த வம்சத்துக்கு குரு வம்சம்னு பேர். குருன்னு ஒரு ராஜா இருந்தான், அவனும் ஒரு ராஜதானியை நிர்மாணித்தான், அதான் குருக்ஷேத்திரம்னு பேர். இப்படி இந்த அஸ்தினபுரத்தில் அஸ்தின்னு ஒரு ராஜா இருந்தான். இந்த அஸ்தியினுடைய வம்சத்தில் வந்தவாள் இவாள்னா. அங்கே அஸ்தினாபுரத்தில் அரசாண்டு வராள் தர்மபுத்திரர். மனசு ரொம்ப விரக்தியாக போய் இத்தனை பேரை கொண்டுட்டுமேனு உட்காந்துருக்காள். அங்கே குழந்தைகளெல்லாம் பறி கொடுத்துவிட்டு ரொம்ப வயசானவாள். அங்கே திருத்தராஷ்டிரனும் காந்தாரியும் தர்மபுத்திரருக்கு பெரியப்பா பெரியம்மா இவாள்லாம் வயசானவாள். அவள்லாம் உட்கார்ந்துருக்காள். அவளுடைய கதையும் அவள் மகாபிரஸ்தானமாகி அவள் மோட்சமடைஞ்ச கதையை இதில் சொல்கிறாள். விதுரங்கிறது யாருன்னா இவருடைய இன்னொரு சித்தப்பா அங்கிள் தர்மபுத்திரருக்கு 3 குழந்தைகள், திருத்தராஷ்டிரர், பாண்டு, அதோடு கூட இந்த விதுரர். இந்த விதுரங்கிறவர் ஒரு வேலைக்காரிக்கு பிறந்த பிள்ளை, விதுரர்னு பேர். அதனால் அவருக்கு க்ஷத்தான்னு சொல்கிறது. அதாவது அந்த காலத்தில் வர்ண ஆசிரமத்தை தர்மத்தைன்னா பரிபாலனம் பண்ண வந்த காலம் அது. அதனால் வர்ணப்படிக்கு சூத்ர ஜாதிக்கும் க்ஷத்ரிய பொண்ணுக்கும் பிறந்த ஒரு குலத்துக்கு க்ஷத்ருன்னு பேர். அதனால் இவருக்கு க்ஷத்தான்னு பேர். இந்த இடத்துல சொல்லுவா பின்னாடி க்ஷத்தானா விதுரருக்கு பேர். அந்த விதுரருடைய தீர்த்த யாத்திரை பண்ணிட்டு வந்தாள். ஏன்னா ரொம்ப மனசு துக்கப்பட்டு தீர்த்த யாத்திரைன்னா இப்படி தேசம் பூரா பர்யடனம் பண்ணுறது, ஒவ்வொரு இடத்துலையும் க்ஷேத்திரங்களுக்கு போய் நதிகளில் ஸ்நானம் பண்ணிவிட்டு அங்கே இருக்கப்பட்ட சுவாமியை தரிசனம் பண்ணி அடுத்த ஊருக்கு போகிறது, இப்படி பண்ணிட்டு வருது. இப்போ கூட நம்மளாம் அப்படி 1 மாதம் 2 மாதம் இந்தியாவுக்கு போய் அங்கேயும் இங்கேயும் அலையிறம் பாருங்கோ. அந்த மாதிரி விதுர தீர்த்த யாத்திரை பண்ண ஆரம்பித்தாள். போய் இப்படி பெரிய நதிகள்லேயும் நல்ல அழகான இயற்கை காட்சிகளையும் பார்த்துட்டு வந்தால் மனசில் இருக்கப்பட்ட தாபம் குறையுமேங்கிறதுக்காக. ஏன்னா அவரை கண்ணாப்பண்ணான்னு பேசிவிட்டான் துரியோதனன். அதனால் துரியோதனனை விட்டு இறங்கி அவர் போயிட்டார் பாட்டு கிளம்பி. அந்த விதுரருடைய தீர்த்த யாத்திரை முடிஞ்சு திரும்பி வந்தாள். தீர்த்த யாத்திரையில் ஒரு பெரிய மகானை சந்தித்தாள், மைத்ரேயர்னு ஒருத்தர். அந்த கதையெல்லாம் சொல்கிறாள் இந்த அத்தியாயத்தில். ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீ ஹரே நமஹ. இந்த 13வது அத்தியாயத்தினுடைய சுருக்கத்தை ஒரு ஸ்லோகத்தினால ஸ்ரீதர வியாக்கியானத்தில் ஸ்ரீதரர் சொல்லிட்டு வராள். நிர்கமோ திருதராஷ்டிரஸ்ய விதுரோக்த்யா த்ரயோதசே உக்தா பௌத்ராபிஷேகேன வக்தும் ராஜ்ஞோ மகாபதம். இந்த 13வது அத்தியாயத்தில் யுதிஷ்டிரர் பேரனான பரீட்சித்துக்கு பட்டாபிஷேகம் செய்து வச்சு அரசன் மகாபிரஸ்தானத்தை அடைஞ்சான்னு சொல்ல வேண்டி, அதனால் விதுரருடைய உபதேசத்தினால் திருதராஷ்டிரர் எப்படி கிளம்பி திருதராஷ்டிரரும் அவருடைய பத்னியான காந்தாரியும் சொல்லிக்கொள்ளாமல் கிளம்பி போயிட்டாளுங்கிற விஷயத்தை சொல்ல போகிறாள். அதான் இந்த திரையோதச அத்தியாயம், ரொம்ப உருக்கமான அத்தியாயம். அத ஸ்ரீமத் பாகவதே பிரதமஸ்கந்தே த்ரயோதசோத்யாயः. ஸ்ரீ ஹரயே நமः. சூத உவாச்ச சூத உவாச்ச சூத உவாச்ச விதுரஸ்தீர்த்தயாத்ராயாம் விதுரः தீர்த்தயாத்ராயாம் விதுரஸ்தீர்த்தயாத்ராயாம் மைத்ரேயாத் ஆத்மனோ கதிம் மைத்ரேயாதாத்மனோ கதிம் மைத்ரேயாதாத்மனோ கதிம் ஞாத்வா அகாத் ஹாஸ்தினபுரம் ஞாத்வா அகாத் ஹாஸ்தினபுரம் ஞாத்வா அகாத் ஹாஸ்தினபுரம் தயாவாப்த விவித்சிதः தயாவாப்த விவித்சிதः தயாவாப்த விவித்சிதः யாவதः கிருதவான் பிரஷ்னான் யாவதः கிருதவான் பிரஷ்னான் யாவதः கிருதவான் பிரஷ்னான் க்ஷத்தா கௌஷாரவாக்ரதः க்ஷத்தா கௌஷாரவாக்ரதः க்ஷத்தா கௌஷாரவாக்ரதः ஜாதைகபக்திர்கோவிந்தே ஜாத ஏகபக்தி கோவிந்தே ஜாதைகபக்திர்கோவிந்தே ஜாதைகபக்திர்கோவிந்தே தேभ्यश्चोपररामः தேभ्यश्च उपररामः தேभ्यश्चोपररामः तं बन्धुम् आगतं दृष्ट्वा तं बन्धुमागतं दृष्ट्वा तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धर्मपुत्रः सहानुजः धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च धृतराष्ट्रः युयुत्सुश्च धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा सूतः शारद्वतः पृथा सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् गान्धारी द्रौपदी ब्रह्मन् गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी सुभद्रा च उत्तरा कृपी सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः अन्याश्च जामयः पाण्डोः अन्याश्च जामयः पाण्डोः ज्ञातयः ससुता स्त्रियः ज्ञातयः ससुता स्त्रियः ज्ञातयः ससुता स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्रत्युज्जग्मुः प्रहर्षेण प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतं प्राणं तन्व इवागतं प्राणं तन्व इवागतम् अभिसङ्गम्य विधिवत् अभिसङ्गम्य विधिवत् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः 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 मुमुचुः प्रेमबाष्पौघं मुमुचुः प्रेमबाष्पौघं मुमुचुः प्रेमबाष्पौघं विरहौत्कण्ठ्यकातराः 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 राजातम् अर्हयाञ्चक्रे राजातमर्हयाञ्चक्रे राजातमर्हयाञ्चक्रे कृतासनपरिग्रहम्। कृतासनपरिग्रहं कृतासनपरिग्रहं तं भुक्तवन्तं विश्रान्तं तं भुक्तवन्तं विश्रान्तं तं भुक्तवन्तं विश्रान्तं आसीनं सुखमासने आसीनं सुखमासने आसीनं सुखमासने। प्रश्रयावनतो राजा प्रश्रयावनतो राजा प्रश्रयावनतो राजा प्राह तेषां च शृण्वतां प्राह तेषां च शृण्वतां प्राह तेषां च शृण्वतां। युधिष्ठिर उवाच युधिष्ठिर उवाच युधिष्ठिर उवाच अपि स्मरथनो युष्मत् अपि स्मरथनो युष्मत् अपि स्मरथनो युष्मत् पक्षच्छाया समेधितान् पक्षच्छाया समेधितान् पक्षच्छाया समेधितान्। विपद्गणात् विषाग्न्यादेः विपद्गणात् विषाग्न्यादेः विपद्गणात् विषाग्न्यादेः विपद्गणात् विषाग्न्यादेः मोचिता यत् समातृकाः मोचिता यत् समातृकाः कया वृत्त्या वर्तितं वः कया वृत्त्या वर्तितं वः कया वृत्त्या वर्तितं वः। चरद्भिः क्षितिमण्डलं चरद्भिः क्षितिमण्डलं चरद्भिः क्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि तीर्थानि क्षेत्रमुख्यानि तीर्थानि क्षेत्रमुख्यानि सेवितानि इह भूतले सेवितानि इह भूतले सेवितानि इह भूतले। भवद्विधा भागवताः भवद्विधा भागवताः भवद्विधा भागवताः तीर्थभूताः स्वयं विभो तीर्थभूताः स्वयं विभो तीर्थभूताः स्वयं विभो। तीर्थीकुर्वन्ति तीर्थानि तीर्थीकुर्वन्ति तीर्थानि तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता स्वान्तस्थेन गदाभृता स्वान्तस्थेन गदाभृता। अपि नः सुहृदस्तात अपि नः सुहृदस्तात अपि नः सुहृदस्तात। बान्धवाः कृष्णदेवताः बान्धवाः कृष्णदेवताः बान्धवाः कृष्णदेवताः। दृष्टाः श्रुताः वा यदवः दृष्टाः श्रुता वा यदवः दृष्टाः श्रुता वा यदवः। स्वपुर्यां सुखमासते स्वपुर्यां सुखमासते स्वपुर्यां सुखमासते। इत्युक्तः धर्मराजेन इत्युक्तो धर्मराजेन इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् सर्वं तत्समवर्णयत्। சர்வம் தத் சமவர்ணயத் யதானுபூதம் கிரமசः யதானுபூதம் கிரமசः யதானுபூதம் கிரமசः வினா யதுகுலக்ஷயம் வினா யதுகுலக்ஷயம் வினா யதுகுலக்ஷயம் நன்வப்ரியம் துர்விஷகம் நன்வப்ரியம் துர்விஷகம் நன்வப்ரியம் துர்விஷகம் நிருணாம் ஸ்வயமுபஸ்திதம் நிருணாம் ஸ்வயமுபஸ்திதம் நிருணாம் ஸ்வயமுபஸ்திதம் நாவேதயத் ச கருணः நாவேதயத் ச கருணः நாவேதயத் ச கருணः துக்கிதான் द्रष्टुमक्षमः துக்கிதான் द्रष्टुमक्षमः दुःखितान् द्रष्टुमक्षमः कञ्चित् कालम् अथावात्सीत् कञ्चित् कालमथावात्सीत् कञ्चित् कालमथावात्सीत् सत्कृतो देववत्सुखम् सत्कृतो देववत्सुखम् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृते भ्रातुः ज्येष्ठस्य श्रेयस्कृते भ्रातुः ज्येष्ठस्य श्रेयस्कृते सर्वेषां सुखमावहन् सर्वेषां सुखमावहन् सर्वेषां सुखमावहन् अबिभ्रदर्यमादण्डम् अबिभ्रत् अर्यमादण्डम् अबिभ्रत् अर्यमादण्डम् यथावद् अघकारिषु यथावत् अघकारिषु यथावदघकारिषु यावद्दधार शूद्रत्वं यावद्दधार शूद्रत्वं यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमः शापाद्वर्षशतं यमः शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यः युधिष्ठिरो लब्धराज्यः युधिष्ठिरो लब्धराज्यः दृष्ट्वा पौत्रं कुलन्धरं दृष्ट्वा पौत्रं कुलन्धरं दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिः लोकपालाभैः भ्रातृभिर्लोकपालाभैः भ्रातृभिर्लोकपालाभैः मुमुदे परयाश्रिया मुमुदे परयाश्रिया मुमुदे परयाश्रिया एवं गृहेषु सक्तानाम् एवं गृहेषु सक्तानाम् एवं गृहेषु सक्तानां प्रमत्तानां तदीहया प्रमत्तानां तदीहया प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः अत्यक्रामत् अविज्ञातः अत्यक्रामदविज्ञातः कालः परमदुस्तरः कालः परमदुस्तरः कालः परमदुस्तरः विदुरा तदभिप्रेत्य विदुरस्तदभिप्रेत्य विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत धृतराष्ट्रमभाषत धृतराष्ट्रम् अभाषत। ஜாயதே ராஜன் நிர்கம்யதாம் சீக்ரம் ராஜன் நிர்கம்யதாம் சீக்ரம் ராஜன் நிர்கம்யதாம் சீக்ரம் பஷ்யேதம் பயமாகதம் பஷ்யேதம் பயமாகதம் பஷ்யேதம் பயமாகதம் பிரதிக்ரியா நயஸ்யேக பிரதிக்ரியா நயஸ்யேக பிரதிக்ரியா நயஸ்யேக குதश्चित् कर्हिचित् प्रभो कुतश्चित् कर्हिचित् प्रभो कुतश्चित् कर्हिचित् प्रभो स एष भगवान् कालः स एष भगवान् कालः स एष भगवान् कालः सर्वेषां नः समागतः सर्वेषां नः समागतः सर्वेषां नः समागतः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं येन चैवाभिपन्नोऽयं येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि प्राणैः प्रियतमैरपि प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत जनः सद्यो वियुज्येत जनः सद्यो वियुज्येत किम् उतान्यैः धनादिभिः किमुतान्यैर्धनादिभिः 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 पितृभ्रातृसुहृत्पुत्रा पितृभ्रातृसुहृत्पुत्राः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयं हतास्ते विगतं वयं हतास्ते विगतं वयम् आत्मा च जरया ग्रस्तः आत्मा च जरया ग्रस्तः आत्मा च जरया ग्रस्तः परगेहमुपाससे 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 अन्धः पुरैव वधिरः अन्धः पुरैव वधिरो अन्धः पुरैव वधिरो मन्दप्रज्ञाश्च साम्प्रतं मन्दप्रज्ञाश्च साम्प्रतं मन्दप्रज्ञाश्च साम्प्रतं विशीर्णदन्तः मन्दाग्निः विशीर्णदन्तः मन्दाग्निः विशीर्णदन्तो मन्दाग्निः सरागः कफमुद्वहन् सरागः कफमुद्वहन् सरागः कफमुद्वहन् अहो महीयसी जन्तोः अहो महीयसी जन्तोः अहो महीयसी जन्तोः जीविताशा यथा भवान् जीविताशा यथा भवान् जीविताशा यथा भवान् भीमापवर्जितं पिण्डं भीमापवर्जितं पिण्डं भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् आदत्ते गृहपालवत् आदत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च अग्निर्निसृष्टो दत्तश्च अग्निर्निसृष्टः दत्तश्च गरोदाराश्च दूषिताः। கரோ தாதா தாராச்ச தூஷிதாக, கரோ தாராச்ச தூஷிதாக, ஹிருதம் க்ஷேத்திரம் தனம் ஏஷாம், ஹிருதம் க்ஷேத்திரம் தனம் ஏஷாம், ஹிருதம் க்ஷேத்திரம் தனம் ஏஷாம் தத்தத்தைஹி அசுபிக்கியத், தத்தத்தைஹி அசுபிக்கியத், தத்தத்தைரசுபிக்கியத், தஸ்யாபி தவ தேகோயம், தஸ்யாபி தவ தேகோயம் கிருபணஸ்ய ஜிஜீவிஷோः, கிருபணஸ்ய ஜிஜீவிஷோः பரைதி அனிச்சதோ ஜீர்ணः, பரைத்யனிச்சதோ ஜீர்ணः, பரைத்யனிச்சதோ ஜீர்ணः, ஜரயா வாசசீவ, ஜரயா வாசசீவ, ஜரயா வாசசீவ, கதஸ்வார்த்தம் இமம் தேகம், கதஸ்வார்த்தமிமம் தேகம், கதஸ்வார்த்தமிமம் தேகம், விரக்தः முக்தபந்தனः, விரக்தோ முக்தபந்தனः, விரக்தோ முக்தபந்தனः, அவிஜ்ஞாதகதிர்ஜஹ்யாத், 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 சவை தீர உதாஹ்ருதः, சவை தீர உதாஹ்ருதः, சவை தீர உதாஹ்ருதः, யஸ்வகாத் பரதோ வேஹ, யஸ்வகாத் வா பரதோ வா இஹ, யஸ்வகாத் வா பரதோ வா இஹ, யஸ்வகாத் பரதோ வேஹ, யஸ்வகாத் பரதோ வேஹ, ஜாத நிர்வேத ஆத்மவான், ஜாத நிர்வேத ஆத்மவான், ஜாத நிர்வேத ஆத்மவான், ஹிருதி கிருத்வா ஹரிம் கேஹாத், ஹிருதி கிருத்வா ஹரிம் கேஹாத், ஹிருதி கிருத்வா ஹரிம் கேஹாத், பிரவ்ரஜேத் ச நரோத்தமः, பிரவ்ரஜேத் ச நரோத்தமः, பிரவ்ரஜேத் ச நரோத்தமः, अथोदीचीं दिशं यातु, अथोदीचीं दिशं यातु, अथोदीचीं दिशं यातु, स्वैरज्ञातगतिर्भवान्, स्वैः अज्ञातगतिः भवान्, स्वैरज्ञानगतिर्भवान्, इतो अर्वाक् प्रायशः कालः, इतोर्वाक् प्रायशः कालः, इतोर्वाक् प्रायशः कालः, पुंसां गुणविकर्षणः, पुंसां गुणविकर्षणः, पुंसां गुणविकर्षणः, एवं राजा विदुरेणानुजेन, एवं राजा विदुरेणानुजेन, एवं राजा विदुरेणानुजेन, प्रज्ञाचक्षुर्बोधिता आजमीधः, प्रज्ञाचक्षुर्बोधिता आजमीधः, प्रज्ञाचक्षुर्बोधितः आजमीढः, छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नो, छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नो, छित्त्वा चक्षुः, छित्त्वा स्वेषु स्नेहपाशान् द्रढिम्नः, छित्त्वा स्वेषु स्नेहपाशान् द्रढिम्नः, छित्त्वा स्वेषु स्नेहपाशान् द्रढिम्नः, निश्चक्राम भ्रातृसन्दर्शिताध्वा निश्चक्राम भ्रातृसन्दर्शित अध्वा निश्चक्राम भ्रातुसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिं प्रयान्तं सुबलस्य पुत्री पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी पतिव्रता चानुजगाम साध्वी पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं हिमालयं न्यस्तदण्डप्रहर्षं हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनाम् इव सत्सम्प्रहारः मनस्विनाम् इव सत्सम्प्रहारः मनस्विनाम् इव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हुताग्निः अजातशत्रुः कृतमैत्रो हुताग्निः अजातशत्रुः कृतमैत्रो हुताग्निः विप्रान्नत्वा तिलगो भूमिरौक्रुक्मैः विप्रान्नत्वा तिलगो भूमि रुक्मैः विप्रान्नत्वा तिलगो भूमिरुक्मैः गृहं प्रविष्टः गुरुवन्दनाय गृहं प्रविष्टः गुरुवन्दनाय गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च न चापश्यत् पितरौ सौबलीं च न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनं तत्र सञ्जयमासीनं तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः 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 गावल्गणे क्व नस्तातः गावल्गणे क्व नः तातः गावल्गणे क्व नस्तातः वृद्धो हीनश्च नेत्रयोः वृद्धो हीनश्च नेत्रयोः वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता अम्बा च हतपुत्रार्ता अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः सुहृत् पितृव्यः क्व गतः सुहृत् पितृव्यः क्व गतः सुहृत् अपि मयि अकृतप्रज्ञे अपि मयि अकृतप्रज्ञे अपि मयि अकृतप्रज्ञे अपि मयि अकृतप्रज्ञे हतबन्धुः स भार्यया हतबन्धुः स भार्यया हतबन्धुः स भार्यया आशंसमानः शमलम् आशंसमानः शमलम् आशंसमानः शमलम् गङ्गायां दुःखितोपतत् गङ्गायां दुःखितः अपतत् गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ पितर्युपरते पाण्डौ पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् सर्वान्नः सुहृदः शिशून् सर्वान्नः सुहृदः शिशून् अरक्षतां व्यसनतः अरक्षतां व्यसनतः अरक्षतां व्यसनतः अरक्षतां व्यसनतः पितृव्यौ। क्व गतावितः, पितृव्यौ क्व गतावितः, पितृव्यौ क्व गतावितः. सूत उवाच, सूत उवाच, सूत उवाच, कृपया स्नेहवैक्लव्यात्, कृपया स्नेहवैक्लव्यात्, कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः, सूतो विरहकर्षितः, सूतो विरहकर्षितः. आत्मेश्वरम् अचक्षाणः, आत्मेश्वरमचक्षाणः, आत्मेश्वरम् अचक्षाणः न प्रत्याहीति पीडितः, न प्रत्याह अतिपीडितः, न प्रत्याहातिपीडितः, न प्रत्याहातिपीडितः. विमृज्याश्रूणि पाणिभ्यां, विमृज्य अश्रूणि पाणिभ्यां, विमृज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मना, विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्यूचे, अजातशत्रुं प्रत्यूचे, अजातशत्रुं प्रत्यूचे. प्रभोः पादौ अनुस्मरन्, प्रभोः पादौ अनुस्मरन्, प्रभोः पादावनुस्मरन्. सञ्जय उवाच, सञ्जय उवाच, सञ्जय उवाच, नाहं वेदव्यवसितं, नाहं वेदव्यवसितं, नाहं वेदव्यवसितं पित्रोर्वः कुलनन्दन, पित्रोर्वः कुलनन्दन, पित्रोर्वः कुलनन्दन. गान्धार्या वा महाबाहो, गान्धार्या वा महाबाहो, गान्धार्या वा महाबाहो, गान्धार्या वा महाबाहो. मुषितोऽस्मि महात्मभिः, मुषितोऽस्मि महात्मभिः, मुषितोऽस्मि महात्मभिः. अथा जगाम भगवान्, अथा जगाम भगवान्, अथ आजगाम भगवान्, अथा जगाम भगवान्. नारदः सह तुम्बुरुः, नारदः सह तुम्बुरुः, नारदः सह तुम्बुरुः. प्रत्युत्थायाभिवाद्याः, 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 प्रत्युत्थायाभिवाद्याः. सानुजो अभ्यर्चयन्मुनिं, सानुजोऽभ्यर्चयन्मुनिं, सानुजः அபியர்ச்சயன்முனிம். இதில் பாட்ட பேதம் இருக்குது, அது விஷய வாக்கியம் சொல்கிறேன் பின்னாடி. சானுஜோ அபியர்ச்சயன் இவே, சானுஜோபியர்ச்சயன் இவே. பிரத்யுத்தாயாபிவாத்யாக சானுஜः அபியர்ச்சயன் இவே. அபியர்ச்சயன்னு இவன்னு ஒரு பாட்டம், அபியர்ச்சயன்னு முனிம்னு ஒரு பாட்டம். இதுக்கு எல்லாம் விஷய வாக்கியம் அழகாக கடலங்குடி பெரியவாள் இருக்காள், ஸ்ரீதர வியாக்கியானத்தை ரொம்ப அழகாக சொல்லியிருக்காள். பிரத்யுத்தாயாபிவாத்யாக சானுஜோபியர்ச்சயன் முனிம். யுதிஷ்டிர உவாச்ச, யுதிஷ்டிர உவாச்ச, யுதிஷ்டிர உவாச்ச. நாகம் வேதகதிம் பித்ரோः, நாகம் வேதகதிம் பித்ரோः, நாகம் வேதகதிம் பித்ரோः. பகவன் क्व गतावितः, பகவன் குவ கதாவிதா, பகவன் குவ கதாவிதா, அம்பாவா ஹத புத்திரார்த்தா, அம்பாவாஹத புத்திரார்த்தா, அம்பாவாஹத புத்திரார்த்தா, क्व गता च तपस्विनी, क्व गता च तपस्विनी, क्व गता च तपस्विनी, कर्णधार इवापारे, कर्णधार इवापारे, कर्णधार इव अपारे, कर्णधार इवापारे, भगवान् पारदर्शकः, भगवान् पारदर्शकः, भगवान् पारदर्शकः। अथा बभाषे भगवान्, अथा बभाषे भगवान्, अथा बभाषे भगवान्, नारदो मुनिसत्तमः, नारदो मुनिसत्तमः, नारदो मुनिसत्तमः। नारद उवाच, नारद उवाच, नारद उवाच, मा कञ्चन शुचो राजन्, मा कञ्चन शुचो राजन्, मा कञ्चन शुचो राजन्, मा कञ्चन शुचो राजन्, यदीश्वरवशं जगत्, यदीश्वरवशं जगत्, यदीश्वरवशं जगत्, लोकाः सपाला यस्येमे, लोकाः सपाला यस्येमे, लोकाः सपाला यस्येमे, वहन्ति बलिमीशितुः, वहन्ति बलिमीशितुः, वहन्ति बलिमीशितुः, स संयुनक्ति भूतानि, स संयुनक्ति भूतानि, स संयुनक्ति भूतानि, स एव वियुनक्ति च, स एव वियुनक्ति च, स एव वियुनक्ति च। यथा गावो नसि प्रोताः, यथा गावो नसि प्रोताः, यथा गावो नसि प्रोताः, तन्त्यां बद्धा च दामभिः, तन्त्यां बद्धाश्च दामभिः, तन्त्यां बद्धाश्च दामभिः, वाक्तन्त्यां नामभिर्बद्धा, वाक्तन्त्यां नामभिर्बद्धा, वाक्तन्त्यां नामभिर्बद्धा, वहन्ति बलिमीशितुः, वहन्ति बलिम् ईशितुः, वहन्ति बलिमीशितुः, यथा क्रीडोपस्कराणां, यथा क्रीडोपस्कराणां, यथा क्रीडोपस्कराणां, संयोग विगमौ इह, संयोग विगमाविह, संयोग विगमाविह, इच्छया क्रीडितुः स्याताम्, इच्छया क्रीडितुः स्याताम्, इच्छया क्रीडितुः स्याताम्, इच्छया क्रीडितुः स्याताम्, तथैवेशेच्छया नृणां, तथैवेशेच्छया नृणां, तथैवेशेच्छया नृणां, यन्मन्यसे ध्रुवं लोकं, यन्मन्यसे ध्रुवं लोकं, यन्मन्यसे ध्रुवं लोकम्, अध्रुवं वा न चोभयम्, अध्रुवं वा न चोभयम्, अध्रुवं वा न चोभयम्, सर्वथा न हि शोच्यास्ते, सर्वथा न हि शोच्यास्ते, सर्वथा न हि शोच्यास्ते, स्नेहादन्यत्र मोहजात्, स्नेहाद् अन्यत्र मोहजात्, स्नेहादन्यत्र मोहजात्, तस्माज्जह्यङ्ग வைக்லவ்யம் தஸ்மாத் ஜஹி அங்க வைக்லவ்யம் தஸ்மாஜ்யங்க வைக்லவ்யம் அஜ்ஞானகிருதம் ஆத்மனः அஜ்ஞானகிருதமாத்மனः அஜ்ஞானகிருதமாத்மனः கதம் த்வநாதா கிருபணா கதம் த்வநாதாः கிருபணாः கதம் த்வநாதா கிருபணாः வர்த்தேரன்ஸ்தே ச மாம் வினா வர்த்தேரம்ஸ்தே ச மாம் வினா வர்த்தேரம்ஸ்தே ச மாம் வினா காலகர்ம குணாதீனः காலகர்ம குணாதீனः காலகர்ம குணாதீனः தேகோயம் பாஞ்சபௌதிகः தேகோயம் பாஞ்சபௌதிகः தேகோயம் பாஞ்சபௌதிகः கதம் அன்யான்ஸ்து கோபாயேத் கதம் அன்யான்ஸ்து கோபாயேத் கதமன்யான்ஸ்து கோபாயேத் சர்ப்பக்ரஸ்தோ யதா பரம் சர்ப்பக்ரஸ்தோ யதா பரம் சர்ப்பக்ரஸ்தோ யதா பரம் அகஸ்தானி சகஸ்தானாம் அகஸ்தானி சகஸ்தானாம் அகஸ்தானி சகஸ்தானாம் அபதானி சதுஷ்பதாம் அபதானி சதுஷ்பதாம் அபதானி சதுஷ்பதாம் ஃபல்கூனி தத்ர மகதாம் ஃபல்கூனி தத்ர மகதாம் ஃபல்கூனி தத்ர மகதாம் ஜீவோ ஜீவஸ்ய ஜீவனம் ஜீவோ ஜீவஸ்ய ஜீவனம் ஜீவோ ஜீவஸ்ய ஜீவனம் ததிதம் பகவான் ராஜன் ததிதம் பகவான் ராஜன் ததிதம் பகவான் ராஜன் ஏக ஆத்மாத்மனாம் ஸ்வதிருக் ஏக ஆத்மா ஆத்மனாம் ஸ்வதிருக் ஏகாத்மாத்மனாம் ஸ்வதிருக் ஏகாத்மாத்மாத்மனாம் ஸ்வதிருக் அந்தரோ அனந்தரோ பாதி அந்தரோ அனந்தரோ பாதி அந்தரோனந்தரோ பாதி பஷ்யதம் மாயயோருதா பஷ்யதம் மாயயா உருதா பஷ்யதம் மாயயோருதா சோயம் அத்ய மகாராஜ சோயம் அத்ய மகாராஜ சோயம் அத்ய மகாராஜ பகவான் பூதபாவனः பகவான் பூதபாவனः பகவான் பூதபாவனः காலரூபோவதீர்ணோஸ்யாம் காலரூபோ அவதீர்ணோஸ்யாம் காலரூபோவதீர்ணோஸ்யாம் அபாவாய சுரத்விஷாம் அபாவாய சுரத்விஷாம் அபாவாய சுரத்விஷாம் நிஷ்பாதிதம் தேவகிருத்யம் நிஷ்பாதிதம் தேவகிருத்யம் நிஷ்பாதிதம் தேவகிருத்யம் அவசேஷம் பிரதீக்ஷதே அவசேஷம் பிரதீக்ஷதே அவசேஷம் பிரதீக்ஷதே தாவத்யூயம் அவேக்ஷத்வம் தாவத்யூயம் அவேக்ஷத்வம் தாவத்யூயமவேக்ஷத்வம் भवेत् यावदिहेश्वरः भवेत् यावदिहेश्वरः भवेत् यावदिहेश्वरः। धृतराष्ट्रः सह भ्रात्रा धृतराष्ट्रः सह भ्रात्रा धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया गान्धार्या च स्वभार्यया गान्धार्या च स्वभार्यया दक्षिणेन हिमवतः दक्षिणेन हिमवतः, दक्षिणेन हिमवतः ऋषीणाम् आश्रमं गतः, ऋषीणाम् आश्रमं गतः, ऋषीणामाश्रमं गतः। स्रोतोभिः सप्तभिर्या वै, स्रोतोभिः सप्तभिर्या वै, स्रोतोभिः सप्तभिर्या वै स्वध्वनि सप्तधां व्यधात्, स्वध्वनि सप्तधा व्यधात्, स्वध्वनि सप्तधा व्यधात्, स्वध्वनि सप्तधा व्यधात्। सप्तानां प्रीतये नाना, सप्तानां प्रीतये नाना, सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते, सप्तस्रोतः प्रचक्षते, सप्तस्रोतः प्रचक्षते। स्नात्वानुसवनं तस्मिन्, स्नात्वा अनुसवनं तस्मिन्, स्नात्वानुसवनं तस्मिन् हुत्वा चाग्नीन् यथाविधि, हुत्वा चाग्नीन् यथाविधि, हुत्वा चाग्नीन् यथाविधि। अभक्ष उपशान्तात्मा, अभक्ष उपशान्तात्मा स आस्ते विगतैषणः, स आस्ते विगतैषणः, स आस्ते विगतैषणः। जितासनो जितश्वासः, जितासनो जितश्वासः, जितासनो जितश्वासः। प्रत्याहृतषडिन्द्रियः, प्रत्याहृतषडिन्द्रियः, प्रत्याहृतषडिन्द्रियः। हरिभावनया ध्वस्तः, हरिभावनया ध्वस्तः, हरिभावनया ध्वस्तः। रजःसत्त्वतमो मलः, रजःसत्त्वतमो मलः, रजःसत्त्वतमो मलः। विज्ञानात्मनि संयोज्य, विज्ञानात्मनि संयोज्य, विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम्, क्षेत्रज्ञे प्रविलाप्यतम्, क्षेत्रज्ञे प्रविलाप्यतम्। ब्रह्मण्यात्मानमाधारे, ब्रह्मण्यात्मानमाधारे, ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे, घटाम्बरमिवाम्बरे, घटाम्बरमिवाम्बरे। ध्वस्तमायागुणोदर्को, ध्वस्तमायागुणोदर्को, ध्वस्तमायागुणोदर्को। निरुद्धकरणाशयः, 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 निरुद्धकरणाशयः। निवर्तिताखिलाहार, निवर्तिताखिलाहार, निवर्तिताखिलाहार। आस्ते स्थाणुरिवाचलः, आस्ते स्थाणुरिवाचलः, आस्ते स्थाणुरिवाचलः। तस्यान्तरायो मैवा भूः, तस्यान्तरायो मैवा भूः, तस्यान्तरायो मैवा भूः। सन्न्यस्ताखिलकर्मणः, सन्न्यस्ताखिलकर्मणः, सन्न्यस्ताखिलकर्मणः। स वा अद्यतनाद्राजन्, स वा अद्यतनाद्राजन्, स वा अद्यतनाद्राजन्। परतः पञ्चमेहनि, परतः पञ्चमेहनि, परतः पञ्चमेहनि। कलेवरं हास्यसि स्वं, कलेवरं हास्यति स्वं, कलेवरं हास्यति स्वं। தச்ச பஸ்மீ பவிஷ்யதி தச்ச பஸ்மீ பவிஷ்யதி தச்ச பஸ்மீ பவிஷ்யதி. தஹ்யமானே அக்னிபிர்தேஹே தஹ்யமானே அக்னிபிர்தேஹே தஹ்யமானே அக்னிபிர்தேஹே பத்யுः பத்னீ சகோட்டஜே பத்யுः பத்னீ சகோட்டஜே பத்யுः பத்னீ சகோட்டஜே. பகிஸ்திதா பதிம் சாத்வி பகிஸ்திதா பதிம் சாத்வி பகிஸ்திதா பதிம் சாத்வி தமக்னிம் அனுவேக்ஷ்யதி தமக்னிம் அனுவேக்ஷ்யதி தமக்னிம் அனுவேக்ஷ்யதி. விதுரஸ்து ததாश्चर्यं விதுரஸ்து ததாश्चर्यं விதுரஸ்து ததாश्चर्यं நிஷாம்ய குரு நந்தனா நிஷாம்ய குரு நந்தனா நிஷாம்ய குரு நந்தன. ஹர்ஷசோகயுதஸ்தஸ்மாத் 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 கந்தா தீர்த்தநிஷேவகः கந்தா தீர்த்தநிஷேவகः கந்தா தீர்த்தநிஷேவகः கந்தா தீர்த்தநிஷேவகः கந்தா தீர்த்தநிஷேவகः. இத்யுக்த்வா தாருஹத் ஸ்வர்கம் இத்யுக்த்வா தாருஹத் ஸ்வர்கம் இத்யுக்த்வா தாருஹத் ஸ்வர்கம். நாரதः சக தும்புருः நாரதः சக தும்புருः நாரதः சக தும்புருः. யுதிஷ்டிரோ வச்சஸ்தஸ்ய யுதிஷ்டிரோ வச்சஸ்தஸ்ய யுதிஷ்டிரோ வச்சஸ்தஸ்ய ஹிருதி கிருத்வா ஜஹாச்சுச்சः ஹிருதி கிருத்வா அஜஹாச்சுச்சः ஹிருதி கிருத்வா ஜஹாச்சுச்சः. ஓம் ஸ்ரீ ஹரயே நமः. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் இதி ஸ்ரீமத்பாகவதே மகாபுராணே பிரதமஸ்கந்தே விதுரோபதேசேன திருதராஷ்டிரமோக்ஷவர்ணனம் நாம த்ரயோதசோऽध्यायः. ஸ்ரீ ஹரயே நமः.